अथ श्रीमन्नारायणीयम् चतुर्विंशतितमं दशकं प्रह्लादचरितवर्णनम्। हिरण्याक्षे पुत्रिप्रवरवपुषा देवभवता हते शोकक्रोधग्लपितधृतिरेतस्य सहजः। हिरण्यप्रारम्भः कशिपुरमराराति सदसि प्रतिज्ञामातेनि तव किल वधार्थं मधुरिपो विधातारं घोरं स खलु तपसि त्वा न चिरतः पुरः साक्षात् कुर्वन् मृगाधैरनिधनम् वरल्लब्ध्वा दृप्तो जगदिह भवन् नायकमिदं परीक्षुन्दन्निद्रा दहरत दिवं त्वामगणयन् निहन्तुं त्वां भूयस्तव पदमवाप्तस्य च रिपोः बहिर्दृष्टेरन्तर्दधितहृदये सूक्ष्मवपुषा न दन्नुच्चैस्तत्राप्यखिल भुवनान्ते च मृगयन् धिया यातं मत्वा स खलु जितकाशीनिमवृते ततोऽस्य प्रह्लादः समजनिसुतो गर्भवसतौ मुनेर्वीणापाणे रधिगतभवद्भक्तिमहिमा स वै जात्यादैत्य शिशुरपि समेत्य त्वयि रतिं गतस्त्वद्भक्तानां वरद परमोदाहरणता सुरारीणां हास्यन् तव चरणदास्यन् निजसुते स दृष्ट्वा दुष्टात्मा गुरुभिरशिशिक्षच्चिरममुम् गुरुप्रोक्तं चासाविदमिदम भद्राय दृढमित्यपा कुर्वन् सर्वन् तव चरणभक्त्यैव ववृधे अद्धितेषु श्रेष्ठं किमिति परिपृष्टेत्थतनये भवद्भक्तिं वर्यामभिगदति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविदन् वधोपायानस्मिन् व्यतनुत भवत्पादशरणे सशूलैराविद्धः सुबहुमथितो दिग्गजगणैः महासर्पैर्दृष्टोऽप्यनशनगरा आरविद्युतः विद्युतः गिरीन्द्रावक्षिप्तोऽप्यहः परमात्मन् नहि विभो दैन्यस्तात्मत्वात् किमपि न निपीडा भजत ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनकः गुरुख्यातद्गेहे किल वरुणपाशैस्तमरुणत् गुरोश्चासान्निध्ये स पुनरनुगान् दैत्यतनयान् भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशिषत् पिता शृण्वन् बालप्रकरमखिलन् त्वत्स्तुतिपरं वृषान्धप्राहैनं कुलहतककस्ते बलमिति बलं मे वैकुण्ठस्तव च जगतान् चापि सबलं स एव त्रैलोक्यं सकलमिति धीरोऽयमगधी अरे क्वासौ सकलजगदात्मा हरिरिते प्रभिन्ते स्मन् स्तम्भन् चलितकरवालोदिति सुतः प्रभिन्ते स्म स्तम्भन् चलितकरवालोदिति सुतः अत्तः
पश्चाद्विष्णो न हि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडयमाम् इति श्रीमन्नारायणीये प्रह्लादचरितवर्णनं नाम चतुर्विंशतितमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ पञ्चविंशतितमं दशकं नरसिंहावतारवर्णनम्। स्तम्भे घट्टयतो हिरण्यकशिपो कर्णौ समाचूर्णयन् आघूर्णयज्जगदण्डकुण्डकुहरो घोरस्तवा भूद्रवः श्रुत्वायं किल दैत्यराजहृदये पूर्वं कदाप्यश्रुतम् कम्पः कश्चन सम्पपातचलितोऽप्यम्भोजभूर्विष्टरात् दैत्येदिषु विसृष्टचक्षुषि महासम्भ्रमिणि स्तम्भतः सम्भूतन्न मृगात्मकन्न मनुजाकार वपुस्ते विभो किं भीषणमेतदद्भुतमिति युद्ध्रान्तचित्ते सुरे विस्फूर्जाद्धवलोग्ररोमविकसत् विकसद्वश्मा समाजृम्भताः तप्तस्वर्णसवर्णघूर्णदति रोक्षाक्षं सटाकेसरः प्रोत्कम्पप्रनिकुम्भिताम्बरमहो जीयातवेदं वपुः व्यातौ व्याप्तमहादरी सखमकं खड्गोग्रवल्गन्महा जिह्वा निर्गमदृश्यमानसुमहा दंश्रायुगोढामरम् उत्सर्पध्वलिभङ्गभीषणहनुं ह्रस्वस्थवीयस्तरग्रीवं पीवरदोषतोद्गतनक क्रूरांशुदोर्भो धूरोल्बणम् व्योमोल्लङ्घिघनाघनोपम घनप्रद्वाननिर्धावितस्पर्धालु प्रकरन्नमामि भवतस्तन्नार सिंहं वपुः नूनं विष्णुरयन्निहन्य मुमिति भ्राम्यद्गदाभीषणम् दैतेन्द्रं समुपाद्रवन्तमधृता धोर्भ्यां पृथुभ्याममुम् वीरो निर्गलितोऽथ खड्गफलके फलकौ गृह्णन् विचित्रश्रमान् वीरो निर्गलितोऽथ खड्गफलकौ गृह्णन् विचित्रश्रमान् व्यावृण्वन् पुनरापपात भुवन ग्रासोऽध्यतन् त्वामहो भ्राम्यन्तन्दितिजाधमं पुनरपि प्रोद्गृह्य दोर्भ्याञ्जवात् भारेत्थोरुयुगे निपात्य नखरान् व्युत्काय वक्षो भुवि निर्भिन्दन्नदिगर्भनिर्भरगल रक्ताम्बुबद्धोत्सवम् पायं पायमुदैरयो बहु जगत्संहारि सिंहारवान् त्यक्त्वा तं हतमाशु रक्तलहरी तिक्तो न मद्वर्ष्मणि प्रत्युत्पत्य समस्तदैत्यपटलीन् चाखाद्यमाने त्वयि भ्राम्यद्भूमिविकम्पितां बुद्धिकुलं व्यालोलशैलोत्करम् प्रोसर्पत्खचरं चराचरमहो दुस्तामवस्थां दधौ तावन्मांसवपाकरालवपुषं घोरान्त्रमालाधरम्
त्वामध्ये सभमिद्धकोपमुषितं दुर्वार गुरुवारवम् अभ्येतुन्न शशाक कोऽपि भुवने दूरे स्थिता भीरवः सर्वे शर्वविरिञ्च वासवमुखा प्रत्येकमस्तोषत भूयोऽप्यक्षतरोषधाम्नि भवति ब्रह्माज्ञया बालके प्रह्लादे पदयोर्नमत्यपभये कारुण्यभाराकुलः शान्तस्त्वं करमस्य मूर्ध्नि समधास् स्तोत्रैरथोद्गायतः तस्या कामधियोऽपि ते निथवरलोकाय चानुग्रहम् एवं नाटितरौद्रचेष्टितविभो श्रीतापनीया भिदश्रुत्यन्तस्फुटगीत सर्वमहिमन्नत्यन्तशुद्धाकृते तत्राधं किलो तत्राधुं पुनरहो कस्त्वं परो लङ्घये प्रह्लादप्रिय हे मरुत्पुरपते सर्वामयात् पाहि माम् इति श्रीमन्नारायणीये नरसिंहावतारवर्णनं नाम पञ्चविंशतितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते।